वक्रोक्त्यलङ्कारः विकस्वरालङ्कारः वा विकस्वरालङ्कारः यस्मिन् विशेषसामान्यविशेषाः स विकस्वरः सः न जिज्ञे महान्तः हि दुर्दर्शाः सागराः इव। यस्मिन् काव्यविशेषे काव्ये विशेषवाक्यार्थस्य उल्लेखनम् अनन्तरं सामान्याभिप्रायस्य उल्लेखनम् पुनः विशेषाभिप्रायस्य यदि उल्लेखनं क्रियते तर्हि विकस्वरालङ्कारः। अर्थान्तरन्यासालङ्कारे किं क्रियते? विशेष अभिप्रायः प्रकट्यते। तादृश विशेष अभिप्रायस्य समर्थनार्थं सामान्याभिप्रायः तत्र कथ्यते अथवा सामान्य अभिप्रायं संसूच्य तस्य समर्थनार्थं विशेष अभिप्रायं कथयन्ति। परन्तु अत्र तथा न। विशेषवाक्यार्थः अनन्तरं सामान्यवाक्यार्थः पुनः विशेषवाक्यार्थः अभिप्रायविशेषः विशेष अभिप्रायविशेषः सामान्याभिप्रायविशेषः पुनः विशेषाभिप्रायविशेषः इति त्रयाणां मेलनं यत्र भवति तत्र विकस्वरालङ्कारः। यत्र कस्यचित् विशेषस्य समर्थनार्थं सामान्यं विन्यस्य तत्प्रसिद्धावपि अपरितुष्यता कविना पुनः विशेषान्तरम् उपमानरीत्या अर्थान्तरन्यासविधया वा विन्यस्यते तत्र विकस्वरालङ्कारः इति निष्कर्षः। अत्रापि तथैव कस्यचित् विशेषस्य अर्थस्य समर्थनार्थं सामान्यार्थः उपयुज्यते। एवञ्च सामान्य अर्थस्य कथनेन यद्यपि विशेषरूपः अर्थः समर्थितो भवति अथापि कवेः नैर्भर्यं नास्ति। पुनः तस्य समर्थनं विशेषरूपेण करणीयम् इति तस्य इच्छा वर्तते। अतः सः किं करोति? पुनः विशेषान्तरम् उपमानरीत्या अर्थान्तरन्यासविधया वा सः विन्यस्यते, कविना विन्यस्यते, कविः विन्यस्यति। तत्र विकस्वरालङ्कारः। सः न जिज्ञे सः न जिज्ञे सः कश्चन प्रसिद्धः राजा आसीत्। सः न जिज्ञे अन्यैः केनापि सः न जितः इति विशेष उपन्यासः अर्थः अत्र कथितः। जिज्ञे इत्यस्य जीजे इति धातुः जयति लिट्लकारः जिगाय जिज्ञतुः जिज्ञुः। आत्मनेपदी मध्ये जयते जयेते जयन्ते, आत्मनेपद्य मध्ये जिज्ञे जिज्ञाते जिज्ञिरे। ज्ञातं वा? अतः सः न जिज्ञे अर्थात् केनापि पुरुषेण अयं राजा नैव जितः इति उक्तम्। कुतः न जितः इति तस्य समर्थनार्थं किं क्रियते? महान्तो हि दुर्दर्शाः इति उक्तम्। ये महान्तः भवन्ति तेषां दर्शनं कर्तुं येन केनापि न शक्यते। अयमपि राजा महान् वर्तते, अतः तस्य न दर्शनं तस्य तदुपरि जयं प्राप्तुं नैव शक्यते। अतः सः दुर्दर्शः, अतः सः दुर्दर्शो वर्तते इति उक्तम्। एवञ्च अनेन सामान्यवाक्येन सः न जिज्ञे इति विशेषवाक्यार्थः यद्यपि समर्थितः, परन्तु कवेः अत्र तुष्टिः परितोषः नैव पूर्णरूपेण सञ्जातः। अतः पुनः उपमानरूपेण किञ्चित् वदति। सागराः इव इति पुनः विशेष अभिप्रायं प्रकटयति। यथा सागरः महान् भवति, सागरस्य उपरि यः कोऽपि जयं प्राप्तुं शक्नोति वा? नैव शक्नोति। महान् वर्तते सागरः। यथा सागरः महान् भवति
अथवा सागराः महान्तः भवन्ति तदुपरि यस्य कस्यापि जयं प्राप्तुं नैव शक्यते तद्वदेव एते महान्तः दुर्दर्शाः अन्यैः दर्शयितुम् अशक्याः अतः अयमपि राजा महान् वर्तते एतदुपरि जयं प्राप्तुम् अन्यस्य यस्य कस्यापि न सञ्जातः जयं प्राप्तुं न सुशकम् अभूत् इति अत्र उक्तम् अतः अत्र विकस्वरालङ्कारः तदेव उच्यते राजा न जिज्ञे केनापि न जितः इति विशेषोपविन्यासः कृतः तस्य समर्थनार्थं किं कृतं महान्तः दुर्दर्शा हि इति सामान्येन समर्थनं कृतं परन्तु ततश्च उपमानरीत्या पुनः सागरा इव इति पुनः अन्यः विशेषः अत्र उपन्यस्तः एवञ्च विशेषोपन्यासः सामान्यार्थं सामान्यमर्थं महतां दुर्जयत्वं दृढयति दृढं करोति इति अत्र विकस्वरालङ्कारः various special statement is substantiated by a general statement and that is again that is substantiated by a special statement by way of analogy or samarthya samarthaka bhava so it is vikaswara alankara here he was never vanquished for great men are invincible like the oceans. No, this is the example. Here, the particular statement that he was never vanquished, that is the particular statement. That is substantiated by the general statement, that is great men are invincible. And that in turn, so this general statement is supported by an Vishesha, special statement. So this general statement is also supported by an special statement, supported by the analogy of the oceans. So here this is like double Arthantaranyasa. एवं समीचीनं करेक्ट् नैव अत्र त्वया यदुक्तं तथा न अत्र एवं वक्तुं शक्यते सामान्येन विशेषस्य समर्थनं क्रियते चेत् अर्थान्तरन्यास अलङ्कारः अथवा विशेषे वाक्यार्थेन सामान्यवाक्यार्थस्य यदि समर्थनं क्रियते तर्हि अर्थान्तरन्यास अलङ्कारः एवं किल अत्र पुनः उभयमपि प्राप्तम् एकस्मिन् वाक्ये एव उभयविध अर्थान्तरन्यास अलङ्कारोऽपि अत्रैव निक्षिप्तो वर्तते एवञ्च एकस्मिन् प्रदेशे यदि उभयोः मेलनं भवति तर्हि विकस्वरालङ्कारः इति अन्यः एव अलङ्कारः इति उच्यते तावदेव अत्र अर्थान्तर उभयविध अर्थान्तरन्यासः इति कश्चन विभागः नास्ति अन्यः एव अलङ्कारः इति अङ्गीकृतः विकस्वरालङ्कारः इति उच्यते अनन्तरत्नप्रभवस्य यस्य हिमन्न सौभाग्यविलोपि जातम् एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेष्विवङ्कः एतदपि कुमारसम्भवं मध्ये कालिदासः एवं लिखति अनन्तरत्नप्रभवस्य यस्य हिमालयस्य अनन्तरत्नप्रभवस्य अनन्तानि रत्नानि हिमालयमध्ये उपलभ्यन्ते एवञ्च अनन्तानां रत्नानां प्रभवः उत्पत्तिस्थानं किं हिमालयः एवञ्च अनन्तरत्नप्रभवस्य हिमालयस्य उपरि किं भवति हिमं भवति अत्यन्तं शैत्यं भवति हिमं भवति परन्तु एतत् हिमं यद् दृश्यते तत्
सौभाग्यविलोपि न जातं तस्य सौभाग्यस्य तस्य गाम्भीर्यस्य सौन्दर्यस्य वा विलोपि नाशकं न सञ्जातम् अनन्तानां रत्नानां निधिः वर्तते अयं हिमालयः अत्युन्नतः वर्तते वर्ष वर्षस्य आ, वर्षस्य धाता वर्तते सः अतः परन्तु सर्वदा शैत्यं भवति हिमं भवति हिमेन आच्छादितं भवति आच्छादितो भवति स तु पर्वतः एवं किल एवञ्च हिमं वर्तते अतः अत्र सौभाग्यं नास्ति सौन्दर्यं नास्ति इति न वक्तव्यम् सौभाग्यविलोपी इदं हिमं सौभाग्यविलोपी न जातं न सम्पन्नं कुतः एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेष्विवाङ्कः एतत् अस्मिन् भारते सर्वत्रापि इदं वाक्यं प्रयुज्यते सर्वैरपि एको हि दोषः गुणसन्निपाते यः कश्चन पुरुषः वर्तते तस्मिन् पुरुषे बहवः गुणाः सन्ति कदाचित् एकः दोषः वर्तते तदा किं करणीयं भवति गुणसन्निपाते गुणानां समुदायः वर्तते किल तस्मिन् मध्ये यदि एकः दोषः भवति सः दोषः लीनो भवति अन्तर्हितो भवति सः दोषः प्रधानतया नैव भासते कुतः बहूनां गुणानां सन्निधानस्य विद्यमानत्वात् वर्तमानात् एवं किल इति जनरल स्टेटमेंट द्वारा अतः अयं हिमालयः वर्तते तत्र हिमं वर्तते इति एकः दोषः केवलम् अन्यत् पुनः बहवः गुणाः सन्ति तत्र काननं वर्तते प्राणिनः वर्तन्ते अनन्तरं बहूनि रत्नानि तत्र उपलभ्यन्ते अनेकानां नदीनाम् उगमस्थानं वर्तते अतः गुणबाहुल्ये मध्ये हिमं वर्तते इति यदि एकः दोषः भवति स तु दोषः अन्तर्हितो भवति एको हि दोषो गुणसन्निपाते गुणानां सन्निपाते अर्थात् समुदाये सति यद्येको दोषः भवति स तु दोषः निमज्जति अन्तर्हितो भवति तत् विशेषरूपेण प्रकाशं न गच्छति कदाचित् किं भवति मधुरं किञ्चित् खाद्यते मैसूर् पाक् वा लाडु लड्डुका वा किञ्चित् भक्ष्यते कदाचित् किं भवति अन्त्ये कटु किञ्चित् भवेत् अथवा अन्यत् किञ्चित् स्यात् परन्तु तत् विशेषरूपेण दोषत्वेन अस्माभिः नानुभूयते इति जनरल स्टेटमेंट द्वारा विशेष अभिप्रायेण द्वारा सामान्य तत्र विशेषकः एको अनन्तरत्नप्रभोस्य हिमन्न सौभाग्यविलोपि जातम् इति हिमालयस्य प्रस्तावः विशेषरूपेण विशेषवाक्यार्थः विशेष उपन्यासः विशेषस्य अर्थस्य उपन्यासः अत्र विहितः तस्य समर्थनं कथं कृतम् एको हि दोषो गुणसन्निपाते निमज्जति इति जनरल स्टेटमेंट द्वारा विशेषस्य समर्थनं कृतम् परन्तु कवेः एतावता तृप्तिः न सञ्जाता अतः किं कृतवान् किरणेषु अङ्कैव निमज्जति इन्दोः किरणेषु अङ्कैव इदानीम् इन्दुः वर्तते आकाशमध्ये पूर्णिमायाम् इन्दुः भवति चन्द्रः भवति अत्यन्तं प्रकाशवान् परन्तु तन्मध्ये किं वर्तते कश्चन कलङ्कः वर्तते कलङ्कः वर्तते इति सर्वे किं निन्दन्ति वा जनाः चन्द्रं नैव निन्दन्ति चन्द्रवन्मुखं मुखं चन्द्रः इत्येव वदन्ति अतः इन्दोः किरणेषु मध्ये अङ्क इव कश्चन अल्पः अङ्कः यथा दोषाय न भवति तद्वदेव
बहूनां गुणानां यत्र सन्निधानं भवति समुदायः भवति तत्र यदि अल्पः कश्चन दोषः भवति सः दोषः विशेषरूपेण प्रकाशं न गच्छति। अतः हिमालयमध्ये बहूनां गुणानां विद्यमानत्वात् हिमं वर्तते इति यद्येको दोषः अस्माभिराविष्क्रियते तद्दोषः हिमालयस्य हिमालयस्य सः दोषः हिमालयस्य निन्दतां वा अथवा दौर्लभ्यं दुर्बलत्वं वा नैव करोति। अनन्तरत्नप्रभवस्य यस्य हिमन्न सौभाग्यविलोपि जातम् एको हि दोषो गुणसन्निपाते निमज्जति इन्दो किरणेष्विवाङ्कः। वक्रोक्त्यलङ्कारः। वक्रोक्तिः क्लेशकाकुभ्याम् अपरार्थप्रकल्पनम् मुञ्चमानं दिनं प्राप्तं नेह नन्दी हरान्तिके। वक्रोक्तिः अर्थात् वक्रोक्तिः नाम क्लेशेन रूपेण अथवा काक्वा काकुस्वरेण अथवा श्लेषेण अपरार्थकल्पनम् अर्थात् विवक्षितादपि यदि अन्यार्थे वाक्यतात्पर्यकल्पनं क्रियते तर्हि तत्र वक्रोक्तिः अलङ्कारः भवति। इदानीं मुञ्चमानं दिनं प्राप्तं नेह नन्दी हरान्तिके एवं वर्तते। अत्र वक्रोक्ति अलङ्कारः। किं हे प्रिये प्रियां प्रति एवं वदति सः नायकः वदति हे प्रिये मुञ्चमानं तव कोपं त्यज। इदानीं मधुपरी यः कोपः प्रकटितः तत् कोपं त्यजतु भवती। मुञ्चमानं दिनं प्राप्तं दिनं प्राप्तं दिनं नाम अहः दिवसः इदानीं प्राप्तो वर्तते अहः प्राप्तम् इति नायकेन उक्ता नायिका श्लेषेण नायकवाक्यस्य अर्थान्तरं कल्पयित्वा अयं तु एवमेव उक्तवान् रात्रौ अतीव कोपं भवती प्रदर्शितवती। इदानीं सूर्योदयः समुत्पन्नः। रात गई बात गई। रात्रिः गता रात्रि मध्ये यश्च कोलाहलः सञ्जातः स तु गतः। इदानीं नूतनरूपेण सूर्यस्य उदयः सम्प्राप्तः। अतः इदानीं मानं मुञ्च कोपं त्यज इति नायकः नायिकां प्रति उक्तवान्। परन्तु सा एतद्वाक्यं श्रुत्वा अन्यार्थं मनसि कल्पयित्वा सा वदति कल्पयित्वा समादत्ते इह मन्निकटे नन्दी नास्ति इति उक्तवती सा। हे नायका मन्निकटे मत्समीपे नन्दी नास्ति। नन्दी नाम कः? नन्दी नन्दी शिवस्य वाहनं वृषभः नन्दी इति उच्यते। नन्दी मत्समीपे नास्ति इति उक्तवती। किन्तु कुत्र वर्तते? हरान्तिके शिवसन्निधौ वर्तते। नेह नन्दी हरान्तिके शिवस्य सन्निधौ वर्तते इति उक्तवती। अत्र ज्ञातं वा? अत्र कः विशेषः? पद्मावती शीघ्रं वदतु। अलेक्साण्डर् कः प्रश्नः अस्ति? अत्र समीचीनं किं वर्तते चेत् अत्र वाक्यस्य पठनवेलायाम् अस्माभिः तत्र अक्षराणाम् अन्यत्र
संश्लेष्य अर्थः अस्माभिः उपवर्णनीयः। अत्र पश्यतु वाक्यं किं वर्तते? मुञ्चमानं दिनं प्राप्तम् इति वर्तते। सा किम् आलोचितवती? मा मुञ्च, मा मुञ्च, don't leave. She thought like that. मुञ्चमानं न, मा मुञ्च, नन्दिनं प्राप्तं, नन्दी अत्र वर्तते, नन्दिनं प्राप्तम् इति तत्र नायकवाक्यस्य श्लेषेण नन्दिनं प्राप्तं मा मुञ्च इति अर्थं गृहीतवती। शिवस्य समीपे यः नन्दी वर्तते सः नन्दी वृषभः अत्र प्राप्तो वर्तते, तं नन्दिनं मा मुञ्च इति नायकः मां प्रति उक्तवान् इति आलोच्य सा किं कृतवती? नेह नन्दी हरान्तिके इति उक्तवती। नन्दी पुनः मत्समीपे कुत्र वर्तते? अत्र न दृश्यते, शिवस्य सन्निधौ वर्तते इति उक्तवती। एवञ्च इति अर्थान्तरम् अत्र कल्पितं वर्तते। अतः वक्रोक्तिः अलङ्कारः। वक्रोक्तिः श्लेषकाकुभ्याम्, अत्र श्लेषरूपेण अभङ्गश्लेषः सभङ्गश्लेषः इति वर्तते। अत्र सभङ्गश्लेषेण अपरार्थप्रकल्पनं कृतम्, अतः अत्र वक्रोक्तिः अलङ्कारः। मुञ्चमानं दिनं प्राप्तं नेह नन्दी हरान्तिके इति। आचार्य, यदि मा मुञ्च हा, आनाम् इति किम्? तदेव नन्दिनं प्राप्तं नायकः वदति, हे नायिका, नायिकां प्रति वदति, नायिके, हे प्रिये, नन्दिनं प्राप्तं मा मुञ्च। अस्तु, किन्तु अत्र मानं मा मा नम्, आनाम् इति किम्? नम् नम् तत्र योजनीयं, नन्दिनं तथा पठनकाले तथा करणीयं। मा इत्यत्र विच्छेदः। मा मुञ्च, नन्दिनं प्राप्तं, नन्दी वर्तते किल, शिव हरस्य शिवस्य वाहनं नन्दी वर्तते। हे नन्दिनं प्राप्तं पश्यतु इति उक्तवान्। नन्दिनम् इति आलोचितवती। अर्थात् शिवस्य वाहनं वृषभः अस्माकं गृहस्य पुरतः आगतो वर्तते। तदर्थं मा मुञ्चतु नन्दिनं, तदर्थं किञ्चित् आहारं स्वीकृत्य तदर्थं देयं भवति इति उक्तवान् इत्यालोच्य अर्थान्तरं प्रकल्प्य सा नायिका किं कृतवती? नेह नन्दी, अत्र नन्दी कुत्र वर्तते? नन्दी नास्ति एव, हरान्तिके वर्तते, शिवस्य समीपे वर्तते। अतः कथम् अहम् आहारं दास्यामि इति वाक्यस्य अर्थान्तरं यत्र कल्प्यते, अपरार्थः यत्र कल्प्यते तत्र वक्रोक्तिः अलङ्कारः। इदानीं वक्रोक्तेः अपरम् उदाहरणम्। असमालोच्य कोपस्ते नोचितेयम् इतीरित नैमोचितेयम् इति तं ताडयामास मालया। शीघ्रम् अर्थज्ञानं न भवति वक्रोक्ति अलङ्कारे, यतः अभङ्गः भवति, सभङ्गश्लेषः भवति। अतः अत्र पश्यतु, असमालोच्य कोपस्ते, इदानीम् इंग्लिश् मध्ये तद् नोचिते, असमालोच्य कोपस्ते, where a different meaning is attributed to an expressed statement, though through shlesha or kaku, the figure of speech is vakrokti alankara. Here munchamanam dinam praptam nehanandi harantike, asya artha, cast off your anger, the day has dawned, there is no Nandi in here, he is by the side of Shiva, she expressed.
Here, a different meaning is attributed to the statement Munchamanam dinam praptam. Through Shlesha Alankara, through Shlesha, and it is construed as Nandinam praptam ma muncha. Don't leave Nandin who has arrived. And hence, the reply that there is no Nandin here. Thus, this is an example of Vakrokti through Shlesha. Here there is no Kaku. This is through Shlesha. Asamalochyakopaste. Atra naiva uchita iyam iti kakuswarena uchitameva iti arthantaram prakalpya naika naikam malaya talaya masa iti atra vakrokti alankaraha. Nato va? इदानीं नायकः नायिकां प्रति एवं वदति. किं वदति? असमालोच्य कोपस्ते. भवती पुनः सम्यग् आलोचनम् अविधाय अकृत्वा मधुपरि कोपं प्रदर्शयति. असमालोच्य सम्यग् आलोचनं न कृत्वा असमालोच्य ते कोपः न उचिता इयं न उचिता इति ईरिता. इयं न उचिता इति ईरिता सा नायिका नैव उचिता इयं नैव उचिता इयं इति तं ताडयामास मालया इति वर्तते. Here kakuswarena, by a change in the tone and intonation, the statement nochitaha ayam, nochite ayam is construed to mean uchiteyam. It is quite proper, and thus a different meaning is attributed. Here is also atra na ayam na uchita uchite tatra vartate pashyatu asamalochya kopaste atra naiva uchiteyam iti shabdah vartate. नैव उचितेयम् इति शब्दः यः वर्तते तत्र काकुस्वरः तत्र योजनीयः. नैव उचितेयम् इति काकुस्वरः. काकुस्वरभेदेन उचितमेव इति अर्थान्तरं प्रकल्प्य नायिका नायकं मालया स्वहस्ते या माला आसीत् तया मालया नायकं ताडयामास इति वर्तते. अत्र असमालोच्य कोपस्ते. Here सम्यग् आलोचनम् अकृत्वा असमालोच्य कोपः ते कोपः न उचिता न उचिते उचिते नोचिते अयम् नोचिते अयम्. अत्र पदच्छेदः एवं करणीयः. नोचितेयम् इति वर्तते. द्विधा तत्र न उचिता इयम् इत्यपि भवति. उचिते अयम् उचितेयम् पूर्वरूपसन्धिः भवति. उचिते अयम् उचितेयम् इत्यपि भवति. एवञ्च अत्र अल् न भवति. यस् न निक्षिप्तम्. अयं कोपः ते असमालोच्य अयं कोपः ते उचिते नोचिते अर्थात् न उचिते अयोग्यस्थले ते
असमालोच्यते कोपः इति नायकः नायिकां प्रति उक्तवान्। इतीरिता इति श्रुता नायिका किं वदति? नैव उचिता इयम्, अयं नैव उचिता। पुनः अत्र एवं नोचिते अयम् अर्थात् नोचिते अयम् इति अत्र उचितेयम् इयम् उचिता, इयम् उचिता, इयं समीचीना वर्तते इति तं ताडयामास मालया। ज्ञातं वा? इयम् उचिता वर्तते, तव कृते मया यत् क्रियते, इयं क्रिया मया या क्रिया क्रियते इदानीं सा क्रिया अत्यन्तम् उचिता वर्तते इत्युक्त्वा मालया ताडयामास। मालां स्वीकृत्य नायकं प्रति सा ताडनं कृतवती इति अत्र उच्यते। आचार्य द्वितीये अर्थे उचितेयम् इति क्रियापदं वा? क्रियापदं उचितेयं क्रियापदं नैव, तत्र पदच्छेदः उचिता इयम्। अस्तु। प्रथमतः प्रत्ययः प्रथमतः न न उचिते अयम्, अयं कोपः ते कोपः, नोचिते न उचिते स्थले असमालोच्य ते कोपः वर्तते इति नायकः उक्तवान्। तेन एवम् इतीरिता नायिका नैव इयम् उचिता वर्तते, इयं नैव उचिता, उचितेयम् इति सा किं कृतवती? मालया तं पुरुषं ताडयामास इति वर्तते। अतः अत्र काकुस्वरः, काकुस्वरः नाम अस्माभिः तस्य वाक्यस्य उच्चारणकाले तथा करणीयं भवति। इदानीं गीताश्लोकः वर्तते, मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः, एवं किल? अत्र अस्माभिः कथं पठनीयं? मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः, एवं पठनीयं। केवलं मात्राणां स्पर्शाः, इन्द्रियाणां तथा विषयाणां सम्बन्धाः केवलं किं सुखदुःखानां दायकाः भवन्ति वा इति काकुस्वरः। अथवा अतः तत्र पठनं तथा करणीयं। एवं न करणीयं पठनं मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः। नो, इट विल बिकम ए स्टेटमेंट। मात्रा स्पर्शाः इत्यस्य अर्थः कः? इन्द्रियाणां विषयैः साकं यः सम्बन्धः वर्तते, तेन सम्बन्धेन अस्माकं सुखं वा दुःखं वा भवति इति अर्थः। परन्तु तथा नार्थः तत्र। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः इति पठनीयम्। किं केवलं विषयाणाम् इन्द्रियाणां च यदि सम्बन्धः भवति तर्हि सुखं वा दुःखं वा भवति किम् इति काकुस्वरः। न भवति। अभिमानसहिताः एव इन्द्रियाणां विषयाणां सम्बन्धाः सुखदुःखदाः। यदि अस्माकम् अभिमानं भवति तर्हि एव विषयस्य पदार्थस्य विषयस्य इन्द्रियस्य च यदि संयोगः भवति तर्हि सुखं वा दुःखं वा जायते इति अर्थः। तथा पुनः एकवारम् अनन्तरं वदामि। असमालोच्य कोपस्ते नोचितेयम् इतीरिता नैव उचिते, नैव उचिता, इयं नैव उचिता, इयं नैव उचिता किम्
It is the अर्थात् नैव इयं नैव उचिता किं सा वदति इदानीम् इयं नैव उचिता किम् इयं तव नायिका अहम् उचिता न किम् I am not a perfect girl for you. She thought like that. She is expressing like that. Nayaka, what Nayaka told here? Asamalachokopaste nochite ayam anuchite stale ayam kopaha tava naiva uchitaha. Iti Nayakaha kevalam uktavan. तदानीं किं कृतवती इयं किं कृतवती अर्थान्तरं प्रकल्प्य ओहो नोचितेयम् इति रीता नोचितेयम् इत्यस्य सः किं कृतवान् नोचिते प्रदेशे ज्ञातं वा अनुचितस्थले त्वया कोपप्रदर्शितः इति उक्तवान् परन्तु इयं किं कृतवती असमालोच्य कोपस्थे you are always doing you are expressing your anger always in the bad place. Iyam nochita iyam matkrute na uchita. You are not fit for me. You are not become a good girl for me. She thought like that. परंतु अयम किम उक्तवान् अनुचितस्थले भवति सर्वदा कोपं करोति इत्येव उक्तवान् परंतु सा किं ज्ञातवती नोचितेयम् इत्यस्य इयं तव न उचिता no I am not a good girl for you she thought like that and then iyam no uchita I am not good girl good friend for you come on take this one she took a flower and she tadanam kritavati iti vartate atam va tatra sakaswarah असमालोच्यकोपस्थे नोचितेयम् इति रीता नैवोचितेयम् इति तं ताडयामास मालया इति वर्तते अतः शीघ्रम् अस्माभिः हरये नमः